शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं सप्तदशाध्यायं पठामः। सप्तदशाध्याये त्रयोदश श्लोकः पठितः। त्रयोदश श्लोकः अत्र विषयः यज्ञविषये। यज्ञस्य त्रैविध्यम् अर्थात् त्रिविधाः यज्ञाः सन्ति इति। त्रिविधाः यज्ञाः इत्युक्ते सात्विकयज्ञः, राजसयज्ञः, तामसयज्ञः। यदि सात्विकाः पुरुषाः यज्ञम् अनुतिष्ठन्ति कथं कुर्वन्ति, राजसाः पुरुषाः कीदृशं यज्ञम् आचरन्ति अथवा कथम् अनुतिष्ठन्ति, एवमेव तामसाः पुरुषाः यज्ञं कुर्वन्ति चेत् कथं कुर्वन्ति इति तेषां गुणानाम् अनुसारेण तेषां श्रद्धा भवति खलु। सत्त्वगुणस्य अनुसारेण सात्विकी श्रद्धा भवति, रजोगुणस्य अनुसारेण राजसी श्रद्धा भवति, तमोगुणानुसारेण तामसी श्रद्धा भवति। एवमेव सर्वेषु अन्येषु सर्वेषु अपि अनेनैव क्रमेण किम् अन्यत् इदानीं तपः स्वीक्रियते। अनेनैव क्रमेण प्रथमम् आहारविषयः उक्तः, आहारस्य विषयः उक्तः वर्णितः, अनन्तरं च यज्ञविषयः। इदानीं तु तपसः विषये, तपः तपः कीदृशं भवति इति। तपः अपि 6 श्लोकाः सन्ति अत्र। शारीरं मानसं कायिकम् इति त्रिविधं तपः। तपसः त्रैविध्यं। शारीरं तपः कीदृशं वर्तते, मानसं तपः कीदृशं वर्तते, एवमेव वाचिकं तपः कीदृशं वर्तते इति। एवमेव सात्विकं तपः कीदृशं भवति, राजसं तपः कीदृशं भवति, तामसं तपः कीदृशं भवति इति तत्रापि त्रैविध्यं, गुणानुसारेण त्रैविध्यं। त्रिकरणशुद्धि इति त्रिकरण रूपेण त्रैविध्यम्। एवं 6 श्लोकाः सन्ति। त्रिकरणान् स्वीकृत्य, त्रिकरणान् न करणानि, त्रिकरणानि स्वीकृत्य मनः वाक् कायः इति, मनोवाक् काय इति वदामः खलु। मनः वाक् कायमिति त्रीणि करणानि सन्ति। तेषाम् अनुसारेण त्रैविध्यम्। अनन्तरं च सत्त्वगुणः, रजोगुणः, तमोगुणः इति तेषाम् अनुसारेण त्रैविध्यम्। एवं 6 श्लोकाः सन्ति। अद्य चतुर्दश श्लोकादारभ्य करणानां शुद्धिः, त्रयाणां करणानां शुद्धिः, तस्मिन् विषये अत्र पठिष्यामः। 14 श्लोकं पठतु श्रीनिवास। तथैवाचार्य। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। देवद्विजगुरुप्राज्ञपूजनम् इति एक एव समासः। देवद्विजगुरुप्राज्ञपूजनं, शौचम्, आर्जवम्, ब्रह्मचर्यम्, अहिंसा च, एतानि सर्वाण्यपि मिलित्वा एतानि एव न, अन्यान्यपि भवन्ति। मुख्यानि अत्र उक्तानि। न केवलं ब्रह्मचर्यम् अहिंसा, परन्तु अस्तेयम् अपरिग्रहः इत्यादीन्यपि सन्ति। अस्तेयम् अपरिग्रहः सर्वम् इत्यादि सर्वाणि अपि शरीरसम्बन्धि विषयाः अनेके सन्ति खलु। ते सर्वे अपि अत्र स्वीकरणीयाः। एवं ब्रह्मचर्यम् अहिंसा च शारीरं तपः उच्यते। अत्र देवद्विजगुरुप्राज्ञपूजनम् इत्यत्र किम् अर्थः कः? देवाः, द्विजाः, गुरवः, प्राज्ञाः, तेषां सर्वे मिलित्वा देवद्विजगुरुप्राज्ञाः, तेषां पूजनं, देवद्विजगुरुप्राज्ञपूजनमिति तेषां पूजनम्। अर्थः कः इति पठामः। देवः इत्युक्ते देवाः के? देवाः इत्युक्ते ब्रह्म, विष्णु, रुद्रः, शिवः अथवा रुद्रः, ब्रह्म, विष्णु, शिव, एवमेव गणेशः, शक्ति इत्यादयः देवाः सर्वे अपि। देवानां पूजनम्। एवमेव द्विजाः इत्युक्ते के? द्विजाः इत्युक्ते त्रयः खलु। ब्राह्मणक्षत्रियवैश्याः त्रयः अपि द्विजाः इति। अत्र द्विजाः न केवलं द्विजाः, परन्तु ऋषयः इत्यादि सर्वे अपि द्विजाः। एवञ्च गुरवः
गुरवः के भवन्ति माता पिता आचार्यः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इत्यादीनि सर्वाणि उक्तानि खलु ते सर्वे अपि पूजनीयाः एव भवन्ति गुरवः प्राज्ञः प्राज्ञः इत्युक्ते पंडिताः ज्ञानिनः इति पंडिताः ज्ञानिनः ये आत्मज्ञानं प्राप्तवन्तः ते प्राज्ञाः इति प्राज्ञ तेषां सर्वेषामपि पूजनं पूजनम् इत्युक्ते तेषाम् आदरः करणीयः इति उदाहरणतया कश्चित् गुरुः आगच्छति कश्चित् वरिष्ठः आगच्छति प्रत्युत्थाय प्रत्युत्थानमिति उक्तं प्रत्युत्थानमित्युक्ते आसनात् उत्थाय अहं मम सोफायामेव एवं स्थित्वा उपविष्टोऽस्मि सः आगत्य मम पुरतः तिष्ठति इत्येवं मास्तु इति गुरुः कश्चित् आगत्य मम पुरतः तिष्ठति अहं तत्र आसन्दे एव उपविश्य उपविशन्तु इति वदामि चेत् तत् सम्यक् न भवति उत्थाय तेषाम् आगमनं ज्ञात्वा उत्थाय स्वागतं व्याहृत्य आसनं दत्वा एतानि सर्वाणि करणीयानि खलु आवाहनम् इत्युक्ते आवाहनं न स्वागतं स्वागतं देवानां विषये आवाहनम् इति वदामः परन्तु मनुष्याणां विषये आवाहनमिति न वदामः परन्तु स्वागतं वदामः स्वागतम् आसनं पाद्यम् अर्घ्यम् अर्घ्यम् आचमनम् इत्यादीनि न भवन्ति देवानां विषये अर्घ्यम् आचमनम् इत्यादीनि भवन्ति परन्तु गुरूणां विषये अपि अर्घ्यं भवति अर्घ्यम् इत्युक्ते यत्किञ्चित् जलं वा किमपि आगमनानन्तरमेव विलम्बं विना किमपि जलम् इत्यादिकं दत्वा अनन्तरं भोजनादिकम् इत्यादीनि भवन्ति देवानां विषये षोडश उपचाराः उक्ताः खलु आवाहनासनं पाद्यम् अर्घ्यम् आचमनं चैव किं किं तत् श्लोकः अपि वर्तते आवाहनासनं पाद्यम् अर्घ्यम् आचमनं तथा स्नानवस्त्रोपवीतानि गन्धपुष्पे च धूपकं दीपं नैवेद्य ताम्बूले इति दीपं नैवेद्य ताम्बूले प्रदक्षिणविसर्जने इति प्रदक्षिणविसर्जने सो विसर्जनपर्यन्तं विसर्जनम् इत्युक्ते गुरूणां विसर्जनं न कुर्मः परन्तु यदा ते गच्छन्ति तदानीम् असीमान्तमनुव्रजेत् इति वदन्ति खलु किञ्चित् दूरं गत्वा तान् बै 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 इत्यादिकम् इदानीम् आङ्ग्लभाषायां वदामः नमस्कृत्य तेषाम् अनुज्ञां प्राप्य पुनः आगच्छामः एवं गुरूणां पूजनम् एवमेव गुरोः समीपं यदि गच्छामः अथवा देवालयं गच्छामः द्विजानां प्रति गच्छामः गुरूणां विषये वा प्राज्ञानां पण्डितानां विषये वा यदि तत्र गच्छामः चेत् रिक्तहस्तेन नोपेयात् इत्यपि एकं वाक्यं वर्तते रिक्तहस्तेन नोपेयात् अर्थात् गुरुं द्रष्टुं गच्छति कश्चित् रिक्तहस्तेन न गच्छेत् इति न उपेयात् इत्युक्ते न गच्छेत् इति किमपि स्वीकृत्य फलादिकं किमपि स्वीकृत्य गच्छेत् एवमेव गुरूणां विषये अत्र श्लोके किमपि गर्भिणी स्त्री विषये बालानां विषये राजानं पण्डितं गुरुम् इति गर्भिणी स्त्री विषये अपि गर्भिणीं द्रष्टुं गच्छामः चेत् तत्र किमपि स्वीकृत्य गन्तव्यमिति एवमेव राज्ञः दर्शनार्थं यदि गच्छामः चेत् तदानीं तत्र किमपि तोफा उर्दू भाषायां तोफा इति वदन्ति तोफा स्वीकृत्य तत्र गन्तव्यं भवति इत्येवं तत्र नियमः वर्तते खलु एवं देवद्विजगुरुप्राज्ञपूजनं शास्त्रेषु बहूनि तत्र उक्तानि बहूनि उक्तानि शास्त्रेषु नियमाः बहवः नियमाः तत्र उक्ताः गुरूणां गृहं गमनसमये किं करणीयं यदि कश्चित् उत्तमः वरिष्ठः अस्माकं गृहं प्रति आगच्छति चेत् कथं स्वागतं व्याहर्तव्यम् इत्यादीनि शास्त्रेषु उक्तानि एवं शास्त्रोक्तरीत्या तेषां प्रणामं शुश्रूषा इत्यादिकं करणीयमिति पूजनमित्युक्ते एवमेव शौचमित्युक्ते अत्र अस्मिन् सन्दर्भे शारीरं शौचं मानसं शौचमपि मानसं शौचमिति अत्र शारीरं तपः इति उक्तत्वात् शारीरं शौचम् अत्र स्वीकरणीयम् एवमेव आर्जवम् इत्युक्ते अकुटिलत्वं कुटिलभावः मास्तु इति क्रूकेड् थिङ्किङ्ग् अथवा क्रूकेड् बिहेवियर् मास्तु इति क्रूकेड् बिहेवियर् मास्तु आर्जवम् इत्युक्ते ऋजुस्वभावः ऋजुवर्तनं भवतु इति ऋजुवर्तनम् इत्युक्ते स्ट्रेट् बिहेवियर् इति एवमेव ब्रह्मचर्यम् अहिंसा च ब्रह्मचर्यस्य विषये तत्र ब्रह्मणि चरति इति ब्रह्मचारी इति अर्थः वर्तते खलु
परन्तु अत्र शारीरं तपः उच्यते। शारीरम् इत्युक्तत्वात् अत्र स्त्रीणां विषये एव, स्त्रीणां विषये ब्रह्मचर्यम् इत्युक्ते स्वस्त्रीविषये अपि, स्वभार्यायाः विषये अपि ऋतौ भार्यागमनं ब्रह्मचर्यम् इत्युक्तम्। तत्र यद्यपि रामः इत्यादयः सर्वेपि विवाहिताः एव, तथापि ते ब्रह्मचारिणः इति तत्र वर्णनं दृश्यते। श्रीकृष्णः ब्रह्मचारी इति तत्र वयं पठामः। ब्रह्मचारी इत्युक्ते ब्रह्मणि चरति इति न। अत्र ऋतौ भार्यागमनं, यदा भार्या ऋतुमती भवति तस्मिन्नेव समये भार्यागमनं करोति, अन्यसमयेषु न करोति। अन्यसमयेषु करोति चेत् तत् कामभोगार्थमेव भवति। कामभोगार्थं मा करणीयमिति सन्तत्यै एव भार्यागमनं करणीयम् इत्येवं नियमः वर्तते। एवमेव स्वस्त्रीविषये एव एवं वर्तते चेत् अन्यस्त्रीणां विषये किं वक्तव्यम्? अन्यस्त्रीणां दर्शनमपि पापाय एव भवति इति श्लोकाः सन्ति खलु। अष्टविधमैथुनम् इति तत्र नोट्स् मध्ये आसीत् एकं श्लोकमस्ति। एवं श्लोकाः एवं श्लोकद्वयम् एवमस्ति। स्मरणं कीर्तनं केलिः। स्मरणम् अन्यस्त्रीविषये तस्याः स्मरणं, मनसि चिन्तनं, कीर्तनं, तस्याः सम्मुखं गत्वा तस्य प्रशंसां करोति कश्चित्, एवं प्रशंसा। एवमेव केलिः, केलिः इत्युक्ते नर्मभाषणम् इत्यादिकं। प्रेक्षणं, तस्याः तां सर्वदा पश्यति, एवं सर्वदा द्रष्टुमिच्छति अथवा पश्यति एव। एवमेव गुह्यभाषणं, नर्मभाषणं करोति। एवमेव सङ्कल्पः, अध्यवसायश्च, क्रियानिष्पत्तिः एव च इति अष्टाङ्गमैथुनम् इति वदन्ति। अष्टाङ्गयोगवत् अष्टाङ्गमैथुनम् इति। एतं मैथुनम् अष्टाङ्गं प्रवदन्ति मनीषिणः। मनीषिणः इत्युक्ते बुद्धिमन्तः अथवा शिष्टाः, वरिष्ठाः, एवं वरिष्ठाः एवं वदन्ति। विपरीतं ब्रह्मचर्यं, तद्विपरीतं ब्रह्मचर्यम्। अर्थात् स्त्रीणां विषये मनसि अपि सः न तस्य किमपि अधर्म भावनां न स्थापयति मनसि। विपरीतं ब्रह्मचर्यम् अनुष्ठेयं मुमुक्षुभिः एवं ब्रह्मचर्यम् अनुष्ठेयमिति। शारीरं शारीरः विषयः खलु। अत एव ब्रह्मचर्यम् इति शब्देन अत्र शारीरविषयः एव अत्र स्वीकृतः। नोट्स् मध्ये अपि अयं श्लोकः अत्र हिन्दी व्याख्यायाम् आसीत्। हिन्दी व्याख्यायां गीता प्रेस् मध्ये हिन्दी व्याख्यायां अयं श्लोकः अस्ति। ब्रह्मचर्यम् अहिंसा च। अहिंसा इति शब्दस्य अर्थः कः? प्राणिपीडनाभावः इति शङ्कराचार्याः लिखन्ति। प्राणिपीडनाभावः। प्राणिपीडां बहुविधैः बहुभिः प्रकारैः कुर्मः वयं, मनसा वा वाचा वा कर्मणा वा। अत्र शारीरम्, अत्र शारीरः विषयः अत्र उक्तः। अहिंसा, प्राणिपीडनं न केवलं अहिंसा इति शब्दस्य श्रवणेन एव वयम् एवं चिन्तयामः। अहिंसा इत्युक्ते ओ बुद्धः अहिंसां तत्र प्रतिपादितवान् इति। एवम् अस्माकं समाजे एवं किं प्रोपगेण्डा एवमस्ति। यदा आङ्ग्लेयाः अस्माकम् उपरि राज्यं कृतवन्तः, तदानीं के किं कृतवन्तः? ते किं कृतवन्तः? बौद्धविषये, बौद्धधर्मस्य विषये बहु उत्तमान् विषयान् उक्तवन्तः। कस्मात् कारणात् इत्युक्ते इदानीं समाजे बौद्धं नास्ति खलु। बौद्धं नास्ति इति कारणात् बौद्धधर्मस्य विषये बहु सुन्दररूपेण उक्तवन्तः। अनन्तरं च हिन्दू ग्रन्थानां विषये न्यूनीकृत्य दर्शितवन्तः। अत एव अहिंसा इति यदा उच्यते तदानीं बुद्धः एव अस्माकं मनसि आगच्छति। परन्तु अस्माकं ग्रन्थेषु सर्वत्र, बहुषु ग्रन्थेषु अहिंसायाः प्रसक्तिः वर्तते। सर्वत्र अहिंसायाः प्रसक्तिः एव वर्तते। एवम् अत्र ज्ञातव्यम्। हिंसा कस्मात् कारणात् भवति इत्युक्ते कामवशादेव। काम एव क्रोधरूपेण परिणमति। तदेव कामः, क्रोधः, लोभः, मोहः इत्यादीनि सर्वाण्यपि कामस्य परिणामान्येव खलु। परिणामाः एव कामस्य परिणामाः एव कामः, क्रोधः, लोभः, मोहः इत्यादीनि सर्वाणि सर्वे अपि कामस्य परिणामाः एव। अत एव तेषां वशात्, लोभवशात् वा, कामवशात् वा, क्रोधवशात् वा वयं हिंसां कुर्मः। अहिंसा इति शब्देन किं सूच्यते अत्र? तत्र हिंसा इत्यादीनां हिंसावर्जनम् इत्युक्ते मनसि यदा एषा भावना न भवति, कामः, क्रोधः इत्यादि भावनाः न भवन्ति, तदानीम् अहिंसा भवति एव। एवम् अहिंसा च। शारीरं
अहिंसा च शारीरं तप उच्यते शारीरम् इत्युक्ते शरीरसम्बन्धि शारीरं खलु शारीरम् इत्युक्ते शरीरसम्बन्धि शारीरकभाष्यमिति वयं शृणुमः एवं शारीरं तपः इत्युक्ते शरीरप्रधानं सर्वाणि कर्माणि शरीरेण क्रियन्ते खलु शरीरेण एव एतानि कर्माणि शरीरेण क्रियन्ते इति कारणात् शारीरं तपः शरीरेण निर्वर्त्यमानं तपः इति अत्र विषयः शारीरं तप उच्यते इति अनन्तरश्लोके तत्र वाक्यम् इत्युक्ते वाचिकम् अथवा वाङ्मयं तपः इति वाचिकं तपः अथवा वाङ्मयं तपः किं वक्तव्यं कथं वक्तव्यं केन प्रकारेण वक्तव्यं मनुष्यस्य उद्वेजनं न करणीयं यदा किमपि भाषणं कुर्मः तदानीं मनुष्याणाम् उद्वेजनं न कुर्मः इत्यादीनां राजकीयजनाः उद्वेजनं कुर्वन्ति परन्तु मुमुक्षुणा एवं न करणीयं राजकीयजनाः गच्छन्ति इदानीं राजकीय तत्र तापः बहु वर्तते खलु राजकीयतापः सर्वत्र दृश्यते न केवलं सूर्यस्य तापः अपि तु राजकीयतापः अपि परन्तु अत्र मुमुक्षुणा एतत् न करणीयमिति किं वक्तव्यं कथं वक्तव्यं साधुरूपेण वक्तव्यम् इति अस्मिन् श्लोके अस्ति श्रीनिवास कृपया पठतु अनुद्वेगकरम् तथैव आचार्य अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितम् इति एक एव शब्दः प्रियञ्च हितञ्च प्रियहितं च यत् इत्युक्ते यत् वाक्यं यत् इति शब्दः वाक्यम् इति शब्देन अन्वयति अनुद्वेगकरं वाक्यम् अनुद्वेगकरं सत्यं प्रियहितं च यत् वाक्यं भवति इति एवमेव स्वाध्यायाभ्यसनम् एक एव शब्दः स्वाध्यायस्य अभ्यसनं च एव वाङ्मयं तपः उच्यते वाङ्मयम् इति खलु मयट् अत्र प्राचुर्यार्थे प्राचुर्यार्थे एव वाक् प्राचुर्येण इत्युक्ते वाक्येव तत्र भवति सर्वदा इदानीं पूर्वश्लोके शरीरेण निर्वर्त्यमानानि कर्माणि इदानीं वाचा निर्वर्त्यमाणानि कर्माणि किं भवन्ति के एते इत्युक्ते अनुद्वेगकरं वाक्यम् अस्माकं वाक्यानि कथं भवन्ति कदाचित् उद्वेगकराणि भवन्ति उद्वेगः इत्युक्ते तानि वाक्यानि श्रुत्वा श्रोता उद्विग्नः भवति तस्य मनसि उद्वेगः भवति सः उद्विग्नः भवति एक्सैटेड् भवति यदि अस्माकं प्रति वा अन्येषां प्रति वा यदि कमपि अहं निन्दां कस्यापि निन्दां करोमि चेत् तस्य मनसि उद्वेगः भवति खलु सः मां प्रति आगमिष्यति मां प्रति हन्तुं वा किमपि कर्तुं वा आगमिष्यति यदि अन्येषां विषये अहं वदिष्यामि अन्ये जनाः एते जनाः दण्डनीयाः इत्येवं वदामि चेत् तेषां प्रतिक्रोधः उत्पद्यते उद्वेगः उत्पद्यते अथवा असह्यबुद्धिः उत्पद्यते अथवा अधर्मभावना उत्पद्यते एवम् अनुद्वेगकरम् अदुःखकरमिति उद्वेगः इत्युक्ते दुःखः उद्वेगः सर्वदापि दुःखाय एव भवति खलु अनुद्वेगकरम् अर्थात् अदुःखकरमिति वाग्भिः अन्येषां दुःखं ददाति मनुष्यः वाग्भिः एव वाग्बाणः इत्यपि वदन्ति शरीरे यत् बाणं तत् बाणः तत्र यदि भवति चेत् शरीरस्य व्रणं अपगच्छति कस्मिन् कालान्तरे अपगच्छति परन्तु मनसि यः शल्यः तत्र स्थितो भवति तत् वाक्शल्यं बहुकालं वर्तते इति बहुकालं मनसि वर्तते इति कश्चित् श्लोकः अपि वर्तते एवं वाक्यम् अनुद्वेगकरं वाक्यं मास्तु इति एवं अत्र व्याख्यायां किं लिखन्ति इत्युक्ते पररन्ध्रप्रकटीकरणेन उद्वेजनम् इति मधुसूदनव्याख्यायां वर्तते परेषां परमर्माणाम् अर्थात् पररन्ध्राणां प्रकटीकरणेन तेषां मनसि उद्वेगः भवति खलु एवं मनसः उद्वेजनं न करणीयमिति अनुद्वेगकरं वाक्यम् पूर्वमपि अस्माभिः पठितं यस्मान्नोद्विजते लोकान् नोद्विजते च यः इति
श्लोकः पूर्वाध्यायेषु पठितः खलु यस्मान् नोद्विजते लोकः लोकान् नोद्विजते च यः इति। एवमेव सत्यं सत्यम् इति शब्देन किं सत्यं यथा दृष्टवचनं यद्यद् दृष्टमस्माभिः तदेव वदामि इति सत्यं यत् सत्यं भवति शास्त्रेण निर्दिष्टं सत्यं अपि भवति परन्तु अत्र शास्त्रेण यथा दृष्ट इत्युक्ते शास्त्रेषु यत् उक्तं तदपि अत्र स्वीक्रियते अस्माभिः यथा दृष्टं किमपि कश्चित् विट्नेस् वर्तते इति चिन्तयन्तु कश्चित् विट्नेस् किमपि दृष्टवान् यथा दृष्टं सः वदति तदपि सत्यमेव परन्तु शास्त्रेषु दृष्टं शास्त्रे एवं करणीयम् एतत् सत्यमस्ति एतत् असत्यमस्ति इति वदन्ति खलु शास्त्रेषु दृष्टमपि तदपि सत्यमेव तदपि सत्यं तत् तेन प्रकारेण यदि वदामः चेत् तत् सत्यवचनं भवति इति यथा दृष्टार्थवचनम् इति सत्यं प्रियहितं प्रियञ्च सुखञ्च इति प्रियहितं प्रियमित्युक्ते श्रवणकाले हितं भवति प्रियं श्रवणकाले प्रियं भवति श्रवणकाले सुखकरं भवति ओ श्रोतुम् अच्छं सम्यक् भवति परन्तु हितं भवति वा न वा अन्यः प्रश्नः परन्तु अत्र प्रियञ्च हितं च इत्यपि न केवलं प्रियं सत्यं ब्रूयात् हितं प्रियं ब्रूयात् इति वाक्यं वर्तते खलु एवं सत्यं ब्रूयात् प्रियं ब्रूयात् इति वाक्यानुसारेण सत्यप्रियं प्रियहितम् इति अत्र उक्तं प्रियम् उक्तं हितमपि उक्तम् एवं श्रवण न केवलं श्रवणसुखं परन्तु हितम् इत्युक्ते परिणामपथ्यम् इति व्याख्यायां वर्तते परिणामपथ्यम् इत्युक्ते परिणामकाले इति अनन्तरकाले अपि अस्माकं सुखकरं भवति न केवलं श्रवणकाले यत् सुखकरं भवति तत् प्रियम् अनन्तरकाले अपि परिणामे अपि यत् सुखाय भवति तत् हितमिति वाक्यम् एवं वक्तव्यमिति प्रियञ्च हितञ्च वक्तव्यमिति एवमेव स्वाध्यायाभ्यसनं चैव स्वाध्यायस्य अभ्यसनम् अत्र शङ्कराचार्याणां भाष्ये एकः विषयः वर्तते एतानि विशेषणानि सन्ति खलु अनुद्वेगकरम् इति एकं विशेषणं सत्यम् इति एकं विशेषणं प्रियं हितम् इति विशेषणानि सन्ति एतेषां समुच्चयः स्वीकरणीयः इति सर्वेषां विशेषणानां समुच्चयः करणीयः समुच्चयः इत्युक्ते यदा एकं वाक्यं वदामः तदा एतानि सर्वाणि अत्र द्रष्टव्यानि इति एकमपि लुप्तं चेत् इत्युक्ते वाक्यं सत्यं भवति प्रियं भवति हितं भवति अनुद्वेगकरं न भवति चिन्तयन्तु अनुद्वेगकरं भवति चेत् प्रियमपि न भवति तत् त्यक्त्वा अनुद्वेगकरं वाक्यं वदति सत्यं वदति प्रियं वदति परन्तु हितं न वदति चेदपि तत् लुप्तं भवति एव तत् वाक्यं वृथा एव भवति इति एवं विशेषणानां समुच्चयः करणीयमिति वाक्यम् अनुद्वेगकरं भवतु सत्यं भवतु प्रियहितं भवतु इति सत्यं भवतु प्रियहितं भवतु इति अनन्तरं च एकेनापि हीनं चेत् तपः इति न कथ्यते इति एकेनापि विशेषणेन हीनं चेत् हीनम् इत्युक्ते डिवोइड् आफ् इट् इति हीनम् इत्युक्ते डिवोइड् आफ् इट् हीनं भवति चेत् न तत् तपः इति उच्यते इति एवं च अनन्तरं च स्वाध्याय अभ्यसनं स्वाध्यायशब्दस्य अर्थः कः स्वाध्यायोऽध्येतव्यः इति वेदवाक्यं वर्तते खलु स्वाध्यायः अध्येतव्यः इति स्वाध्यायो नाम कः अस्माकं शाखानां वेदशाखा वर्तते सर्वेषां जनानां वेदशाखा वर्तते द्विजानां सर्वेषामपि उदाहरणतया मम शाखा कृष्णयजुशाखा इति सन्ध्यावन्दनसमयेपि अहं कृष्णयजुशाखाध्यायी इति वदामि एवं स्वशाखा वर्तते यद्यपि यजुर्वेदमहं न सम्पूर्णः यत्किञ्चित् पठितमस्ति परन्तु सम्यक् न सम्पूर्णं न पठितमेव तथापि कृष्णयजुशाखाध्यायी इति वदामि एवं स्वाध्यायस्य अभ्यसनम् अवश्यं करणीयमिति एवमेव अस्माकं शास्त्राणि रचितानि वेदाः शास्त्राणि च रचितानि यदा म्लेच्छानाम् आक्रमणम् आसीत् अस्माकं देशस्य उपरि तदानीं तस्मिन्नेव समये बौद्धस्य किं निर्मूलनं कृतं बौद्धधर्मस्य निर्मूलनं कृतम् अस्मिन् विषये महती चर्चा वर्तते
यदा विदेशानाम् आक्रमणं जातं तदा बौद्धानां निर्मूलनं जातं, परन्तु हिन्दूजनानां निर्मूलनं कथं न जातम् इति तत्र चर्चा आसीत्, महती चर्चा वर्तते। अनेके पण्डिताः लिखितवन्तः किं बौद्धाः सर्वेपि तत्र एकत्र एव आरामेषु ते सङ्घटिताः आसन्। आरामेषु एव सर्वे जनाः सङ्घटिताः आसन्। महान्तः तत्र विद्यालयानां निर्माणं, ग्रन्थालयानां निर्माणम् इत्येवमासीत् तेषां प्रक्रिया। परन्तु हिन्दुजनाः कथम् इत्युक्ते तेषां ग्रन्थाः लिखितरूपेण न आसन्। केवलं श्रुतिपरम्परया वेदाः सर्वे वेदानां लेखनं नासीत् खलु। वेदाः कदापि न लिखिताः। यावत् मैक्स् मुलर् तेषां प्रचुरणं कृतवान्, तावत्पर्यन्तं वेदानां तत्र पुस्तकानि न आसन्, वेदानां ग्रन्थाः न आसन्। वेदः श्रुतिपरम्परायामेव आगतः वेदः। एवम् एवमेव न केवलं वेदः, केचित् जनाः चत्वारि वेदाः अपि अधीतवन्तः। केचित् जनाः एकं वेदं, केचित् जनाः द्विवेदी, त्रिवेदी, चतुर्वेदी इति शब्दैः ज्ञाताः खलु एते जनाः। न केवलं वेदानां कण्ठस्थीकरणम्, अपि तु शास्त्राणामपि कण्ठस्थीकरणम्। अद्यापि बहवः जनाः दृष्टाः, अद्यापि बहवः जनाः ते व्याकरणशास्त्रं सम्पूर्णतया कण्ठस्थीकृतवन्तः। एवमेव न्यायशास्त्रं कण्ठस्थीकृतवन्तः, मीमांसासूत्राणि, अन्यानि शास्त्राण्यपि कण्ठस्थीकृतवन्तः अनेके जनाः सन्ति इदानीमपि। वयम् ऊहितुं शक्नुमः, प्राचीनकाले कियन्तः महान्तः पण्डिताः आसन् इति वयम् ऊहितुं शक्नुमः। इदानीन्तनकाले अपि केचन एतादृशाः पण्डिताः केचन तत्र तत्र दृश्यन्ते इत्येवं। पूर्वस्मिन् काले कति जनाः आसन्? सर्वे बहवः जनाः एवमेव आसन्। द्रष्टुं बाह्यदृष्ट्या अयं ज्ञानी वा अज्ञानी वा मूर्खो वा न वक्तुं शक्नुमः। बाह्यदृष्ट्या सामान्यजनः एव दृश्यते। परन्तु यदा वसन्तकाले सम्प्राप्ते काकः पिकः इतिवत् सः यदा सन्दर्भानुसारेण सः वक्तुं शक्नोति इति। एवम् अनेके ब्राह्मणाः पण्डिताः इत्यादयः ते सर्वत्र व्याप्ताः आसन्। एकत्र बौद्धाः एव एकस्मिन्नेव तत्र आरामे न स्थितवन्तः, परन्तु सर्वत्र ग्रामेषु सर्वत्र व्याप्ताः आसन्। ग्रामे ग्रामे गत्वा तेषां हननं कर्तुं न शक्यते। ये जनाः पट्टणेषु आसन् ते सर्वेपि निहताः आसन्। उदाहरणतया काशी, मथुरा इत्यादि प्रदेशेषु ये जनाः आसन् तेषां हननं कृतं। परन्तु सर्वेषु ग्रामेषु गत्वा तेषां हननं तत्र न शक्यं भवति खलु। एवमेव हिन्दूमतस्य निर्मूलनं न कर्तुं तत्र शक्तं न ते न कर्तुं अशक्नुवन्, ते कर्तुं न शक्नुवन्, अथवा न कर्तुं न शक्नुवन्। परन्तु बौद्धानां बौद्धधर्मस्य निर्मूलनं ते कृतवन्तः। सम्पूर्ण आल्मोस्ट् सम्पूर्णरीत्या कृतवन्तः। परन्तु हिन्दूधर्मस्य निर्मूलनं न कर्तुं शक्नुवन्तः इति। एवं तत्र स्वाध्यायाभ्यसनम् इति अस्माकं परम्परायाम् उत्तमः विषयः। अस्माकं परम्परायाः रक्षणार्थम् अत्यन्तम् उपयुक्तः विषयः। इदानीन्तनकाले सर्वाणि शास्त्राणि तत्र इंटरनेट् मध्ये आगतानि। यदि इंटरनेट् अपि केनचित् कारणेन यदि भग्नं भवति चेत् तदानीं द्रष्टव्यं। परन्तु तस्याः किं सॉल्यूशन्स् भवन्ति इति मन्ये। स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। वाङ्मयं, वाक्मयं, मयट् शब्देन अत्र प्राचुर्यार्थः। वाक् एव तत्र प्रचुररूपेण वर्तते इति कारणात् सर्वत्र अनुद्वेगकरं वाक्यं, सत्यं वाक्यम् इत्यादि सर्वत्रापि वाचः एव अथवा वाक् प्राचुर्यमेव वर्तते इति कारणात् वाङ्मयं तपः इति उच्यते। समयः अनन्तरश्लोकं पठितुं शक्नुमः। मनः प्रसादः, श्रीनिवासः कृपया पठतु। मनः प्रसादः सौम्यत्वम्।
मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। मुनिः प्रसादः एक एव शब्दः। मनः प्रसादः इत्युक्ते मनसः प्रसादः इति। प्रसादः इति शब्दः पूर्वमपि अस्माभिः दृष्टः। प्रसादे सर्वदुःखानां हानिरस्योपजायते इति। प्रसन्नमनसो ह्याशु आशु बुद्धिः पर्यवतिष्ठते इति। प्रसादः प्रसन्नः इति। प्रसन्नं मनः प्रसादः इति। प्रसादः इति मनसः प्रसादः, प्रसन्नं मनः इति। मनः प्रसादः, सौम्यत्वं, मौनम्, आत्मविनिग्रहः इति एक एव शब्दः। आत्मनः विनिग्रहः, आत्मनः इत्युक्ते अन्तःकरणस्य विनिग्रहः इति। एवं भावसंशुद्धिः, भावस्य संशुद्धिः, भावसंशुद्धिः इति एतत् तपः मानसम् उच्यते। एतत् सर्वमपि मानसं तपः उच्यते। मानसम् इत्युक्ते मनस्सम्बन्धि, मनस्सम्बन्धि तपः उच्यते। अथवा मनसा निर्वर्त्यं तपः इति। एवम् अत्र मनः प्रसन्न प्रसादः, प्रसादः इत्युक्ते कथं भवति? प्रसादबुद्धिः कदा भवति? यदा अस्माकं सर्वत्र परितः एसि प्रकोष्ठः वर्तते, करेण्ट् अपि वर्तते, झटिति एलेक्ट्रिसिटि लोपः भवति चेत् मनसि उद्वेगः आगच्छति। मनः प्रसादः तत्र लुप्तो भवति। एवं सुखवस्तूनि अथवा भोगसाधनानि सर्वाणि अस्माकं परितः भवन्ति चेत् यः प्रसादः भवति सः अत्र न विवक्षितः। वस्तूनि सर्वाण्यपि भोगसाधनानि सन्ति, सम्यक् सर्वं समीचीनमस्ति इति प्रसादबुद्धिः भवति चेत् सा बुद्धिः अत्र न उक्ता। तान् सर्वान् अनपेक्ष्य, तानि सर्वाणि वस्तूनि अनपेक्ष्य यदि वस्तु भवति चेत् वा न वा तस्य तितिक्षा भवति, मनसि तितिक्षा भवति। एवं तत्र चित्तशुद्धिकारणात्, यदा चित्तशुद्धिकारणात् मनसः कालुष्यनिवारणार्थ, मनसि कालुष्यं वर्तते, रागद्वेषादयः वर्तन्ते, तेषाम् अपसरण कारणात् तेषाम् अपसारणं जातं, तेषां किं न्यूनीकरणं जातं। तेषां न्यूनीकरणेन या चित्तशुद्धिः भवति, या प्रशान्तता भवति मनसि, या प्रसन्नता भवति, स एव मनः प्रसादः इति अत्र उच्यते। मनसः प्रसन्नता, स्वच्छता, निर्मलत्वमिति मधुसूदनाचार्याः विषयचिन्ताराहित्यम् इति वर्णयन्ति। विषयचिन्ताराहित्यम्, यदि अस्माकं मनसि विषयः इत्युक्ते सेन्स् ऑब्जेक्ट्स् इति, तेषां विषये चिन्ता भवति चेत्, मया एतत् प्राप्तव्यम् इति मनसि चिन्ता भवति चेत् मनः प्रसादः कथं भवति? मनः प्रसादः न भवति एव। अर्थात् अयं मुमुक्षुः साधकः रागद्वेषादि चित्तमलानां निर्मूलनं कृतवान्, एवमेव तृष्णा इत्यादीनपि न्यूनीकृतवान्। अत एव मनः प्रसादः वर्तते इति। यद्यपि पर्याप्तं धनमपि नास्ति, किमपि नास्ति, परन्तु सः आनन्दी भवति, सः आनन्दी दृश्यते। तादृशः मनुष्यः, तस्य मनः प्रसादः वर्तते इति वक्तुं शक्नुमः। मनः प्रसादः, सौम्यत्वं, सौम्यत्वम् इति शब्दस्य सौमनस्यम् इति लिखितं। सौमनस्यम् इत्युक्ते मनः, सौमनस्यम् इत्युक्ते उत्तमं मनः, सुमनः इति खलु, सौमनस्यम्। अर्थात् अन्येषां प्रति किं शुद्धबुद्धिः भवति, तेषां विषये अहितं न इच्छति, लोकहितैषी भवति, सर्वेषां विषये हितैषी भवति इति। हितैषी इत्युक्ते वेल् विशर् इति आङ्ग्लभाषायां वदामः। हितैषी, हितम् इच्छति इति हितैषी खलु। एवं लोकविषये अर्थात् अन्येषां जनानां विषये हितैषी भवति, सर्वेषां हितमेव इच्छति, अहितं न इच्छति। अयं मम शत्रुः, अस्य एवं भवतु, तस्य पादः कुण्ठितो भवतु इति वा, हस्तः अपगच्छतु इति वा न चिन्तयति। लोकहितैषी भवति, अन्येषां विषये हितैषी, शुद्धभावः वर्तते तस्य मनसि इति। सर्वेषां सुखमिच्छति। मनः प्रसादः, सौम्यत्वं। सौम्यत्वम् इत्यत्र तत्र अन्यः व्याख्याकारः लिखितवान्, न केवलम् आकारसौम्यत्वम्, उपरि बहिर्दृष्ट्या सौम्यत्वं दृश्यते, परन्तु अन्तः सौम्यत्वं दृश्यते। अन्तः कुटिला बुद्धिः वर्तते। यथा डिप्लोमेट्स् वर्तन्ते,
डिप्लोमेट्स् बहिर्दृष्ट्या पश्यामः चेत् अत्यन्तं स्वेव् SUAV स्वेव् इति भवन्ति खलु अत्यन्तं डिग्निफैड् अत्यन्तं सौम्यत्वं तत्र तेषां वाचि वा आकारे वा बाह्याकारे अत्यन्तं सौम्यत्वं दृश्यते परन्तु मनसि कुटिलत्वं वर्तते अत्र एवं न भवति सौम्यत्वं वर्तते आकारसौम्यत्वं मनसः अपि सौम्यत्वं भवति अनन्तरं च मौनं मौनमिति कारणं मौनम् इति शब्दस्य अर्थः कः मौनं तत्र मनसः संयमनं मुनेर्भावः मौनं खलु मुनेः भावः मौनं शब्दस्य अन्यः अर्थः अपि वर्तते खलु आत्मचिन्तनम् इत्यपि अर्थः भवति अर्थात् आत्मविचारं करोति इति अर्थः वर्तते मनसः संयमनं मनसः निग्रहणं मधुसूदन सरस्वती व्याख्यायां निदिध्यासनाख्यमिति ते लिखन्ति निदिध्यासनमिति वर्तते खलु श्रवणं मननं निदिध्यासनमिति वर्तते खलु निदिध्यासनाख्यं मौनमिति शब्देन निदिध्यासनं ते वर्णयन्ति परन्तु मनसः नियमनं मौनं वाङ्नियमनं मौनं मुनेः भावः मौनमिति अनन्तरं च आत्मविनिग्रहः आत्मशब्देन अत्र मनः एव अन्तःकरणमेव आत्मविनिग्रहः इत्युक्ते मनसः नियन्त्रणं विषयेभ्यः इत्युक्ते सेन्स् आब्जेक्ट्स् मनः सर्वत्र सेन्स् आब्जेक्ट्स् पृष्ठतः धावति खलु तस्य नियन्त्रणं करणीयम् अस्माभिः एवं तदेव अत्र उक्तं मनसः अन्तःकरणस्य विनिग्रहः इति एवमेव भावसंशुद्धिः भावस्य संशुद्धिः भावः इत्युक्ते अर्थः इति वदामः अस्य श्लोकस्य भावार्थः इति वदामः भावः इत्युक्ते अभिप्रायः इति यदा वयं किमपि वदामः चेत् तस्य वचनस्य संशुद्धिः इत्युक्ते शुद्धिः प्यूरिटी इति संशुद्धिः इत्युक्ते तत्र अस्माकं वचने सर्कासम् इत्यादि न भवति सर्कासम् सेटैर् इन्नेण्डो इति वदामः खलु एतादृशी बुद्धिः न भवति अस्माकं मनसः शुद्धिः यथा भवति तदानीं वाचः अपि शुद्धिः भवति एव वाक्शुद्धिः अपि भवति एव मनसः शुद्धिः न भवति चेत् वाक्शुद्धिः अपि न भवति मनसि यद् वर्तते वाचि अपि तदेव आगच्छति इदानीं तु मनसः संशुद्धि विषये अत्र चर्चा वर्तते भावसंशुद्धिः शङ्कराचार्याणां भाष्ये परैः व्यवहारकाले अमायित्वम् इति ते लिखन्ति अमायित्वं न अमायिकत्वम् इति अमायावित्वं मायावी इति शब्दस्य अर्थः कः माया तस्य अस्ति इति मायावी माया इत्युक्ते हिपोक्रसी फाल्स् बिहेवियर् इति अमायावित्वम् इत्युक्ते स्ट्रेट् फार्वर्ड् अमायावित्वं तत्र कुटिलत्वं न भवति किमपि वञ्चना न कापि वञ्चना भवति इति भावसंशुद्धिः अर्थात् रागद्वेषादिवियुक्तं भवति हितं भवति भावसंशुद्धिः अभिप्रायः यद्यद् उच्यते अस्माकं मनसि यत् भवति तस्य संशुद्धिः अस्माकम् अभिप्रायस्य संशुद्धिः भवति अर्थात् परेषां हितमेव इच्छामः परन्तु अहितं न इच्छामः इत्येवम् अमायावित्वं यद्यत् मनसि भवति तत्र सेटैर् इत्यादिकं न भवति भावसंशुद्धिः इत्येतत् तपः मानसम् उच्यते मानसं तपः मानसम् इति तपः इति शब्दः नपुंसकलिङ्गशब्दः खलु अतः मानसं तपः इति मानसं तपः उच्यते चित्तशुद्धिकारणात् तस्य मनसि प्रसन्नता वर्तते एवमेव मनसः मालिन्यानां दूरीकरणात् अथवा अपाकरणात् प्रसन्नता भवति एवमेव दुराचाराणां वर्जनेन सदाचाराणां स्वीकरणे अपि दुराचाराणां वर्जनेन सदाचाराणां स्वीकारेण अपि मनसः प्रसन्नता भवति एवं मनःप्रसादः सौम्यत्वम् इत्यादीनि सर्वाण्यपि मिलित्वा मानसं तपः इति उच्यते मानसं तपः उच्यते भावसंशुद्धिः एतत् सर्वमपि मानसं तपः इति उच्यते इति अत्र इदानीं त्रयः श्लोकाः पठिताः कश्चित् प्रश्नः वर्तते वा धन्यवादः आचार्य प्रश्नः नास्ति आचार्य त्रयः श्लोकाः अद्य पठिताः
तपसः विषये तपसः इत्युक्ते वाचिकं तपः वाङ्मयं वाचिकम् इत्युक्ते वाङ्मयं वाचकं वाङ्मयम् एक एव शारीरं तपः मानसं तपः वाङ्मयं तपः इति मनः वाक् शरीरम् इति त्रीणि करणानि सन्ति खलु त्रयाणां करणानां विषये तपः कीदृशं भवति इति अत्र अद्य श्रुतमस्माभिः अत्र विरमामः हरिः ओं तत्सत्